नमस्ते, सुप्रभातम्। आगच्छतु आगच्छतु, उपविशतु। नमस्ते, सुप्रभातं। सर्वं कुशलं वा? आमां, सर्वं कुशलम्। एतस्याः पठनं कथं प्रचलत् अस्ति? सम्यक् एव चलति। एषा कलायां क्रीडायामपि निपुणा अस्ति। अस्तु, धन्यवादः। परन्तु भूगोलशास्त्रायां न्यूनम् अङ्कां प्राप्तवती। आम्, सत्यम्। इतोपि किञ्चित् समयप्रबन्धनम् आवश्यकम्। समये सर्वं करोति चेत् इतोपि अवधानं दातुं शक्यते। गृहकार्यम् अपि समये करणीयम्। अस्तु, इतः परम् एषा समयं परिपालयति। इदानीमेव समयप्रबन्धनं, पठनं, पुनरावर्तनं करोति चेत् अग्रिमवर्षे 10मा कक्षा परीक्षायाः कृते सुलभं भवति। अस्तु, धन्यवादः। शुभं भवतु। किमपि संशयम् अस्ति चेत् कदापि पृच्छतु।